Namaskaram. Happy Navratri to you all. We will continue to seek the blessings of Goddess Adi Parashakti through the verses of Adi Shankaracharya's Saundarya Lahari. Today, we will be chanting Shlokams 21 and 22. तटिल्लेखा तन्वीं तपनशशि वैश्वानरमयीं निषण्णां षण्णाम् अप्युपरि कमलानां तव कलां महापद्माटव्याम् मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरी भवानि त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वम् इति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवी मुकुन्द ब्रह्मेन्द्र स्फुटमकुट नीराजितपदा